श्रीमद वाल्मीकि रामायणम युद्ध कांडम चतुर्दश सर्ग निशाचरेन्द्र निशम्य वाक्यम् सख कुंभकर्णस्य च गर्जितानि विभीषणो राक्षसराज मुख्यम् उवाच वाक्यम् हितमर्थयुक्तम् वृतो हि ब्राह्मणतर भोगराशीष चिंता विशसुस्मित रतीक्ष्णवदंश्रः पञ्चाङ्गि पञ्चाङ्गुली पञ्च सीता सीतामहाहिस्तवकेन राजन् यावन्न लङ्कां समभि द्रवन्ति बलीमुखा पर्वतकूटमात्राः दंशायुदाशैव नकायुदाश प्रदीयतां दाशरथाय मैथिली यावन्न गृह्णन्ति श्रीरां शिवामाना रामे रामेरिता राक्षसपुङ्गवानां वज्रोपमा वायुसमानवेगाः प्रदीयतां दाशरथाय मैथिली न बकरण इंद्रा तो न कुंभकर्णेन्द्र जो वच राजा महापाश्व महोदर वकुंभकुंभ तथा स्थात समर्ता युधि राघव से जीवन सुम से न मोक्ष्यसे गुप्त सविराप्यथवा मरद्भि नवास नभो न पात अलं मनु निशम्य वाक्यम् तु विभिष्णस्य सताफः प्रहस्तो वचनम् बबाशे ननु भयं विद्मनः दैवते भ्यो नदा नवे भ्यो प्यत्वा कदाचित् न महोरगेभ्यो भयं न संख्ये पतगोरगेभ्यः कथं नु रामाद्भविता भयं नो नरेन्द्रपुत्रस्त समरे कदाचित् प्रहस्तवाक्यं त्वहितं निशम्य विभीषण राजहितानुकांक्षी ततो महार्थं वचनं बभाषे धर्मार्थ कामेषु निविष्ट प्रहस्य राजा च महोदरस्य त्वं कुम्भकर्णस्य यथा भजत बु ब्रवीत रामं प्रति तन्न वाक्यं यथा गतिस्वर्गमधर्म बुद्धिः वदस्तु रामस्य मया त्वया च प्रहस्य सर्वैरपि राक्षसैर्वा कथं भवेद् धर्तविशारदस्य महानमं तर्तुमिवा प्लुवस्य इवाप्लवस्य धर्मप्रधानस्य महारथस्य इक्ष्वाकुवंशप्रभवस्य राज्ञः पुरोऽस्य पुरोऽस्य देवाश्रयताविधस्य कृत्येषु शक्तस्य भवन्ति मूढाः तीक्ष्णा न तावत्तव कङ्कपात्रा दुरासदाराघव विप्रमुक्ताः विद्वा शरीरं प्रविशन्ति बाणाः प्रहस्य तेनैव विकस्थसे त्वम् न तावत् प्रविशन्ति कायं प्राणान्ति कास्ते शनितुल्यवेगाः शिता शराघव विप्रमुक्ता प्रहस्य तेनैव विकस् विकत्तसे त्वं न रावणो नातिबलस्त्रिशीशो न कुम्भकर्णस्य सुतो निकुम्भः न चेन्द्रजिद् दाशरथी प्रसोड़ वारणे शक्र समर्थ वेदातको वापी नातको वाति कायोतिर महात्मा अकंपन सामन सार स्था न शक्ता युधि राघव अयम च राजा व्यसनाभूत मित्रैर मित्र अन्वास ्यते राक्षसनाशनार्थे तीक्ष्णप्रकृत्या ह्य समीक्ष्यकारी अनन्त भोगेन सहस्रमूर्ध्ना नागेव भीमे नमः महाबलेन बलात् परीक्षिप्तमिमम भवन्तु राजा नमुच्छिप्य विमोचयन्तु यावद्दिकेशग्रहनात् सुवृद्भिहि समेत्य सर्वेहि परिपूर्णकामैहि निगृह्य राजा परिरक्षितव्यो भूतैर्यथा भीमबले गृहीतः तुवारि सागरेण प्रच्छाद्य मानस्तस्तरया भवद्भिः युक्तस्त्वयं नारय तारयितुं समेत्य काकुस्त पाताल मुखे पतन सह इदं पुरस्यास्य सराक्षसस्य राज्ञश्च पत्यं ससुहृज्जनस्य सम्यग्दि ि वाक्यं स्वमतं ब्रवीमि नरेन्द्रपुत्राय ददातु मैथिलीं परस्य वीर्यं स्वबलं च बुद्ध्वा स्थानं क्षयं चैव सतैव वृद्धिं तथा स्वपक्षेऽपि अनुमृत्य अनुमृश्य बुद्ध्या वदे क्षमं स्वामिहितं समन्त्री इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे चतुर्दशः सर्गः